परिकल्पितः आचारप्रभव धर्मो धर्मस्य प्रवरच्युतः सुषयप्युतरो देवाः महाभूतानि धातवः लिङ्गमालिङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विश्वमहद्भूतं पृथग्भूताम्यमेकसः श्रीलोकाम्याम्यभूतात्माभुङ्क्ते विश्वभुरव्ययः यमं समं भगवता विश्वान्यासेन कीर्तितम् श्रेयः प्राप्तं सुखामि च विश्वेश्वरमजं देवं जगतः प्रभवव्ययम् वयं दिये पृष्ठराक्षं न देयान्ति पराभवम् अधेयान्ति पराभवमोम् नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानाम